घोरकष्टोद्धरणस्तोत्र श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारीन् सुकीर्ते घोरात् नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वतो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं भुक्तिं च मुक्तिं भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपटे नियतो भक्त्या सत् श्रीदत्तप्रियो भवेत् श्रीवासुदेवानन्दसरस्वतीस्वामिविरचितं घोरकष्टोद्धरणस्तोत्रं श्रीपादराजं शरणं प्रपद्ये श्रीगुरुदेव दत्त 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 श्रीगुरुदेव दत्त